संक्रमणं संक्रमणं संस्कृत संक्रमणं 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 संस्कृत संक्रमणं। वंदे संस्कृत मातरं। सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी कार्तिक शुक्ल चतुर्थ्याः बुधवासरस्य तदनु 20-उत्तर-2000 वर्षस्य नवंबर् 18 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाणा। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका जाह्नवी पुलवर्ति। वार्ता संपादकः श्रीसामलमोहनवर्यः। अद्यतनवार्ताः। उत्तरभारतस्य जम्मू-काश्मीर उत्तराखण्ड राज्यद्वये गत कतिचिद्भ्यः दिवसेभ्यः अत्यल्पतापमानकारणात् वृक्षाणाम् उपरि, गृहाणाम् उपरि, मार्गेषु च अधिकहिमपातः भूत्वा प्रजाः अतीव कष्टम् अनुभवन्ति। तथैव भारतराजधानी देहली, हरियाणा, पंजाब इत्यादिषु राज्येषु अधुना अत्यल्पतापमानः 16 डिग्री सेल्सियस् अनुवर्तते इति च वातावरणशाखा समसूचयत्। भारते गत 15 वर्षेषु लव् जिहाद् सर्वत्र प्रसारितम्। केचन महम्मदीययुवकाः हिन्दूबालिकाः आकर्ष्य विवाहं कृत्वा धर्मपरिवर्तनाय आदिशन्ति, मारयन्ति च। अतः एतादृशानां युवकानाम् उपरि 5 वर्षाणि यावत् कठिनकारागारशिक्षां संस्थापनाय विनूतननियमान् परिकल्पयितुं मध्यप्रदेशस्य गृहमन्त्री श्रीमान् नरोत्तम मिश्रा महोदयः प्रयतते। एतदर्थम् आगामि शासनसभासमावेशेषु नूतनप्रपत्रकं संस्थाप्य अनुमोदनाय प्रयतिष्यामहे इति गृहमन्त्रीवर्यः अवोचत्। भारतराजधानी देहल्यां केषुचित् प्रदेशेषु करोना नियमान् प्रजाः नानुपालयन्तीति कारणात् महानगरे करोना प्रपीडिताः दिनदिनम् अभिवर्धन्ते। तस्मात् कारणात् केषाञ्चन विपणीनां पिधानं कर्तुं मुख्यमन्त्री श्रीमान् केज्रीवाल् वर्यः विचिन्तयति। आन्ध्रप्रदेशे अस्य मासस्य 20 दिनाङ्के तुङ्गभद्रानद्याः पुष्कराणि मुख्यमन्त्रिणा श्रीमान् जगन्महोदयेन आरप्स्यन्ते। एषु पुष्करेषु भागग्रहीतारः प्रथमम् अन्तर्जालमाध्यमेन अवश्यं पञ्जीकरणं कृत्वा चीटिकाः स्वीकुर्युरिति। चीटिका स्वीकर्तृभ्यः जनेभ्यः एव पुष्करस्नानार्थम् अवकाशः। एकचीटिकया एव जनद्वयमपि गन्तुम् अवकाशः भविष्यतीति। एतदर्थम् अधिकारिणः तुङ्गभद्रा पुष्करालु 2020 इति नाम जालपुटमेकं ह्यः आरब्धवन्तः। अनन्तपुरं पुट्टपर्तिस्थाने अद्यारभ्य सत्यसाई बाबा महोदयस्य 95तमजयन्ती महोत्सवाः प्रातः वेणुगोपालस्वामिनः रथोत्सवेन आरभ्यन्ते। 22 दिनाङ्के सत्यसाई विश्वविद्यालयस्य स्नातकोत्सवं, तदनन्तरं 23 दिनाङ्के सत्यसाई महोदयस्य जयन्तीकार्यक्रमं प्रशान्तिनिलये साई कुल्वन्त् महाप्रकोष्ठे अधिकारिणः निर्वहन्तीति च समाचारः। भाग्यनगरे बृहन्नगरपालिकायाः निर्वाचनार्थं सर्वे संसिद्धाः अभवन्। अद्यारभ्य 20 दिनाङ्कपर्यन्तं नामिनेशन्स् स्वीकरणं प्रचलति। आगामि डिसेम्बर् मासस्य 1 दिनाङ्के निर्वाचनमतदानकार्यक्रमः भविष्यति। तदनन्तरं डिसेम्बर् 4 दिनाङ्के एव फलितांशान् ईसी अधिकारिणः प्राकटयिष्यन्तीति च समाचारः। तेलङ्गाणायां करोना कारणात् प्रायः गत 8 मासेभ्यः चलनचित्रमन्दिराणि न प्रचलन्ति। ह्यः केन्द्रसर्वकारस्य सूचनानुगुणं तेलङ्गाणासर्वकारः चित्रमन्दिरे 50% आसन्दान् एव परिपूर्य सामाजिकदूरं पालयन्तः चलनचित्रमन्दिराणि सञ्चालनार्थम् अवकाशम् अददात् इति वार्ताः। अद्यतनं सुभाषितम्। धर्मार्थकाममोक्षाणां शारीरं साधनं च यत् महतात्मनोऽधिगम्यते
तत्प्रयत्नेन शारीरमिह पालयेत्। अर्थात् धर्मस्य अर्थस्य मोक्षस्य च संसाधनाय शरीरमेव प्रधानं भवति। अतः स्वीयशरीरस्य संरक्षणं महता प्रयत्नेन कुर्यात्। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान्।